श्री शिवपंचकम प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयं वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात् संसक्तकर्णोत्पलां स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृतां वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रभोद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासित भोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयं वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात् संसक्तकर्णोत्पलां स्निग्धं बिम्बफलाधरं प्रहसितं
नीलाललालङ्कृताम् वन्दे याजुषवेदघोषजनकम् वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकम् ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रभोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभम् भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात् संसक्तकर्णोत्पलाम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृताम् वन्दे याजुषवेदघोषजनकम् वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकम् ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रभोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणि
प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओंकारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम्। एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः। प्रालेयाचलमिन्दुकुन्दधवलम् गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनं विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात् संसक्तकर्णोत्पलाम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृताम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रभोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओंकारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम्। एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे
गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभम् भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात् संसक्तकर्णोत्पलां स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृताम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अरधेन्दुद्युतिभालपिङ्गलजटा भारप्रभोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात्
संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृताम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रबोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालः प्रालेयाचलमिन्दुकुन्दधवलम् गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसत् संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृताम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रबोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं
व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासित भोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभम् भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात् संसक्तकर्णोत्पलाम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृताम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रभोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासित भोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम्
एतानि पंचवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिन्दुकुन्दधवलम् गोक्षीरफेनप्रभम् भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसात् संसक्तकर्णोत्पलाम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृतां वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रभोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितम् पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पंचवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिन्दुकुन्दधवलम् गोक्षीरफेनप्रभम् भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनम् विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयम् वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं
व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृतां वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रबोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपाल प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहनात् ज्वालावलीलोचनं विष्णु ब्रह्ममरुद्गणार्चितपदां ऋग्वेदनादोदयं वन्दे हंसकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमं गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणललसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृतां वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तराम् संवर्ताग्निगतिप्रतकनक प्रस्पर्धितेजोमयम् गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिभालपिङ्गलजटा भारप्रबोद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः
कालाभ्रभ्रमराञ्जनद्युतिनिभम् व्यावृत्तपिङ्गेक्षणम् कर्णोद्भासितभोगिमस्तकमणि प्रोत्फुल्लदृष्टाङ्कुराम् सर्पाप्रोतकपालसुक्तिसकला व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्तनिरूपितं च परमं षड्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मातिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीड्यन्ति नन्दनवने सह लोकपालैः।